इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अब्रवीत् यत् कोरोना महामार्याः अनन्तरं नवाचारस्य वैश्विक तन्त्र प्रणाल्याः आवश्यकता अस्ति। प्रधानमन्त्री सबलम् अकथयत् यत् कोरोना विषाणोः प्रकोपस्य द्वितीयं चरणं समेधते नूतन प्रकरणानां अन्वीक्षणाय आवश्यकाः पदक्षेपाः उत्थापनीयाः। देशे साम्प्रतं यावत् सार्ध त्रिकोटि जनेभ्यः कोरोना सूच्यौषधानि प्रदत्तानि। असमे विधानसभा निर्वाचनस्य प्रथमचरणाय प्रचाराभियानं सजवं प्रवर्तते। भारत बांग्लादेशौ जलसंसाधन क्षेत्रेषु सहयोग वर्धनाय सहमतौ जातौ। अपि च महिला क्रिकेट प्रतियोगितायां दक्षिण अफ्रीका दलेन भारतीयं दलं पराजितम्। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य राष्ट्रं ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभि सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। प्रधानमन्त्री नरेन्द्र मोदी अब्रवीत् यत् कोरोना महामार्याः अनन्तरं नवाचारस्य वैश्विक तन्त्र प्रणालेः आवश्यकता अस्ति। श्रीमान् मोदी अद्य अपराह्ने अन्ताराष्ट्रिय सम्मेलनं सम्बोधयति स्म। सम्मेलनस्य विषयः आपदातः पुनः यथास्थितिं प्राप्तुं आधारभूत संरचना इति आसीत्। प्रधानमन्त्री सविशेषं न्यगादीत् यत् महामारी कालः अस्मभ्यं सन्देशं प्रादात् यत् वयं सर्वेपि परस्परं निर्भराः स्मः। सकलमपि जगत् अस्ति अन्योन्याश्रितम्। न तु कश्चन निर्धनः देशः, नैव च धनिकः। प्रत्युत पूर्वतः पश्चिमं यावत् उत्तरतः दक्षिणं यावत् सर्वे एव कोरोना इति वैश्विक आपदया दुष्प्रभाविताः आसन्। इदानीं च महामार्याः उन्मूलनाय सकलमपि जगत् प्रतिबद्धं वर्तते। प्रधानमन्त्री नरेन्द्र मोदी सबलम् अकथयत् यत् कोरोना विषाणोः प्रकोपस्य द्वितीयं चरणं समेधते। समेधमानानां प्रकरणानां कारणानि अवश्यं ज्ञेयानि। तेनोक्तं यत् नूतन प्रकरणानां अन्वीक्षणाय आवश्यकाः पदक्षेपाः उत्थापनीयाः। श्रीमान् मोदी निर्दिष्टवान् यत् यथाशीघ्रं स्थितेः नियन्त्रणाय त्वरितं निर्णायकस्य कार्याचरणस्य आवश्यकता अस्ति। असौ समसूचयत् यत् विगते सप्ताहे एव देशस्य 70%-मितेभ्यः जनपदेभ्यः 150%-मितं महामार्याः प्रकरणानि पुष्टिंगतानि। असौ राज्यानां केन्द्रशासित प्रदेशानां च मुख्यमन्त्रिभिः समं मन्त्रयति स्म। भारतं कोरोना सूच्यौषध प्रदानाभियाने प्रतिदिनं नूतनाः उपलब्धीः अधिगच्छति। देशे साम्प्रतं यावत् सार्ध त्रिकोटि जनेभ्यः कोरोना सूच्यौषधानि प्रदत्तानि। स्वास्थ्यमन्त्रालयेन ज्ञापितं यत् भूयोऽपि 675,000,000 स्वास्थ्यकर्मिभ्यः प्रथमतया सूच्यौषधानि प्रदत्तानि सन्ति। सम्प्रते देशे स्वस्थतामितिः प्रवर्ध्य 90.56% संजाता अस्ति। असमे विधानसभा निर्वाचनस्य प्रथमचरणाय प्रचाराभियानं सजवं प्रवर्तते। अवधेयमस्ति यत् राज्ये त्रिषु चरणेषु निर्वाचनानि भविष्यन्ति। तत्र प्रथमे चरणे 47 विधानसभायाः संसदीय क्षेत्रेभ्यः मतदानं विधास्यते। एतदर्थं च प्रवर्तमानमासस्य 27 दिनांकः निर्धारितः अस्ति। अपरत्र तमिलनाडोः विधानसभा निर्वाचनेभ्यः भाजपादलेन प्रत्याशित्रययुता अन्तिमा सूचिः अद्य प्रकाशिता। ध्येयं यत् भारतीय जनता पार्टीति दलं राज्ये 20 आसनेषु स्पर्धते। एतदतिरिच्य केरलेपि विधानसभा निर्वाचनानि आलक्ष्य प्रचाराभियानं तीव्रीभूतम्। नामांकन प्रक्रियायाः समापनं शुक्रवासरे भविष्यति। तत्रैव निर्वाचनायोगेन कोरोना काले अस्मिन् शान्तिपूर्णं व्यवस्थितं च मतदानं आयोजयितुं सर्वविधाः आवश्यकाः उपायाः प्रकल्पिताः सन्ति। भारत बांग्लादेशौ जलसंसाधन क्षेत्रेषु सहयोग वर्धनाय सहमतौ जातौ।
एतेष् नदी जलावंटन प्रदूषण न्यूनीकरण नदी तट सुरक्षा प्लव प्रबंधन नदी प्रबंधनैः सहिताः विषयाः सम्मिलिताः सन्ति। बांग्लादेशे भारतीय उच्चायोगस्य विज्ञप्तौ उक्तमस्ति यत् संयुक्त प्राविधिक समूहः अस्मिन् सन्दर्भे परामर्शं प्रदास्यति। संयुक्त नदी आयोगस्य अन्तर्गतं भारत बांग्लादेशयोः जल संसाधनानां सचिवस्तरीयं सम्मेलनं ह्यः नवदिल्ल्यां जातम्। भारतीय प्रतिनिधिमण्डलस्य नेतृत्वं जलसंसाधन नदी विकास गंगा पुनरुद्धार विभागस्य सचिवः पंकज कुमारः अकरोत्। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयं आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च newsonair चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। निर्वाचन आयोगस्य एकं दलं निर्वाचनेष् प्रतिभागिनां द्वारा कृतव्ययस्य सीमां परीक्षितुं नियुक्तम् अस्ति। इदं स्वकीयं प्रतिवेदनं मासान्ते प्रदास्यति। अस्मिन् दले निर्वाचनायोगस्य द्वारा चत्वारः सदस्याः नियोजिताः। एतद् अद्य लोकसभायां विधिन्यायमन्त्री रविशंकरप्रसादः एकस्मिन् लिखितोत्तरे अवदत्। हिमाचल प्रदेशस्य मण्डीतः भारतीय जनता पार्टीति दलस्य सांसदः रामस्वरूपः शर्मा नवदेहल्यां स्वावासे मृतः सम्प्राप्तः। आरक्षिणः आत्महत्यायाः प्रकरणस्य अन्वेषणं कुर्वन्तः सन्ति। द्विषष्टि वर्षदेशीयः दिवंगतः नेता स्वप्रकोष्ठे मृतः प्राप्तः। भाजपा दलेन अद्य शर्मणः मृत्युसूचनानन्तरं संसदीय समितेः सम्मेलनं निरस्तीकृतम्। प्रधानमन्त्री नरेन्द्र मोदी एकस्मिन् ट्वीट लेखे स्वकीयाः संवेदनाः प्रकटितवान्। सममेव गृहमन्त्रिणा अमितशाहेन अपि रामस्वरूप शर्मणः अकालमृत्योः उपरि शोकः प्रकटितः। पूर्वतन केन्द्रीय मन्त्री भाजपा नेता च श्रीमान् दिलीप गांधी अद्य पञ्चत्वे विलीनः। सः कोरोना महामार्याः पीडितः आसीत् तथा च देहल्याम् एकस्मिन् निजी चिकित्सालये उपचाराधीनः आसीत्। श्रीमान् गांधी नवषष्टि वर्षदेशीयः आसीत्। प्रधानमन्त्री नरेन्द्र मोदी गृहमन्त्री अमितशाहः च तं प्रति स्वसंवेदनाः प्रकटितवन्तौ। प्रशासनं ब्रूते यत् वैक्सीन मैत्री इति प्रकल्पानुसारं विदेशेभ्यः सूच्यौषध आपूर्तिः देशे पर्याप्त सूच्यौषध उपलब्धतानुगुणमेव क्रियते। देशे सूच्यौषध पर्याप्ततायाः निरीक्षणं निरन्तरं समित्या क्रियते। विदेशमन्त्री डॉ एस जयशंकरः उभयोः सदनयोः वैक्सीन मन्त्री सन्दर्भे उक्त वक्तव्यं प्राकाशयत्। वैक्सीन मैत्री इति प्रकल्पः जनकेन्द्रित नीतेः उदाहरणम् अस्ति। अनेन सम्पूर्णे विषये ज्ञातं भवेत् यत् भारतं स्वार्थं विहाय सम्पूर्ण विश्वस्य मंगलाय कार्यं करोति। प्रवर्तमाने खरीफ विपणन सत्रे भूयोपि अशीत्यधिक शतशतस्य मीट्रिक टनमितस्य धान्यस्य क्रयणं विहितम्। विगते वर्षे अस्मिन् एव अवधौ विहितस्य क्रयणस्य अपेक्षया प्रायः 14% अपि अधिकस्य क्रयणं विहितम् अस्ति। ध्यातव्यमस्ति यत् अस्मिन् वर्षे विहितेन खरीफ क्रयणेन 99 लक्षतः अपि अधिकाः कृषकाः लाभान्विताः जाताः। पश्चिम बंगाले वामपंथी दलस्य कांग्रेसस्य च मध्ये संघटनं जातम्। एतदालक्ष्य भाजपा दलं भृशं निन्दति यतो हि उक्तं दलद्वयं केरले निर्वाचन नीति विषये परस्परं विरोधं प्रदर्शयति। एकस्मिन् ट्वीट लेखे वरिष्ठ भाजपा नेता केन्द्रीय मन्त्री प्रकाश जावडेकर केरल मुख्यमंत्रिण पिनारई विजयनस्य कांग्रेसे कस्यचित् विश्वास नास्ति इति टिप्पणीम् उद्दिश्य अलिखत् यत् उभयोः नीतिः परस्परं विरोधयुक्ता अस्ति। महिला क्रिकेट प्रतियोगितायाः अन्तिमायाम् एकदिवसीय प्रतिस्पर्धायां लखनऊ नगरे दक्षिण अफ्रीका दलेन भारतीयं दलं पराजितम्। भारतद्वारा स्थापितस्य 89% धावनांकानां लक्ष्यं दक्षिण अफ्रीका दलेन सारल्येन अधिगतम् इति वार्ताः।